तत्रगमचिन्त्यं च कूटस्थमचलं ध्रुवम् सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः. Very nice pronunciation. Another time, same Adhyay. Abhyase prasamarthosi. मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि. अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुर्यादात्मवान्. Very nice. Very nice. One last thing. Kulyalinga stutirmauni. सन्तुष्टो येन केनचित् अनिकेतस्थिरमतेर् भक्तिमान् मे प्रियो नरः. ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते तेषामहं समुद्धर्ता